वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमं दानन्दसन्दोह बन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपां गलीला माङ्गल्यदासु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपाप्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनं गतन्त्रम् आकेकरस्तिककनीनिकपश्मनेत्रं भूत्यै भवेन्मम भुजङ्गस्याङ्गनायाः कालाम्बुदाळिललितो रसिकैटभारे दाराधरे स्फुरति या तटितं गनेव मातः समस्तजगतां महनीयमूर्ति भद्राणि वेदिशतु भार्गवनन्दनायाः बाह्यान्तरे मुरजितः श्रितकौस्तुभेय हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रदमतः खलु यत्र भावात् माङ्गल्यभाजि मधुसूदनमन्मथेन मय्यापतेत्तदिह मन्दरमीक्षणार्धं मन्दालसं च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधार मस्मिन्न किञ्चन विहङ्गसिसौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टविशिष्टमतयोऽपि यया दयार्थ दृष्टा स्त्रीविष्टपपदं सुलभं भजन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्ते भुवनैकगुरोस्तरुण्ये सृच्यै नमोऽस्तु शुभकर्मफलप्रसूच्यै रच्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सर्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै
नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोज्जतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः संतनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवळतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिग्गस्तिभिः कनककुम्भमुखावसृष्टा स्वर्गावहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी मशेषलोकादिनाथगृहिणी ममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृतिमिं दयायाः बिल्वाटवीमज्जलसरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्बोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनपाणिना ललाटे लिखितामक्षरपङ्क्तिमस्य जन्तोः परिमार्जय मातरं घृणाते धनिकद्वारनिवासदुःखदोङ्घ्रीम् अम्बोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तगृहं मुरारेः कारुण्यतया कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दं स्तुवन्ति ये स्तुतिभिरमोभिरन्महं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिकां गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशयाः ॐ कनकदारास्तोत्रं यत्शङ्कराचार्यनिर्मितं त्रिसञ्जम्यः पठेन्नित्यं स कुबेरसमो भवेत्।